ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। परिभाषेन्दुशेखरे अंतरंगानपि विधीन् बहिरंगो लुग्बाधते इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। परिभाषायाः ज्ञापकत्वविषये हरदत्ताचार्याणाम् आशयः, तेषाम् आशय निराकरणं, वार्तिकरीत्यैव एषा ज्ञापकसिद्धा इति निरूपणं, सुपोधातुप्रातिपदिकयोः इति लुग्विषये एव एषा प्रवर्तते इति मतम् उपन्यस्य लुक्सामान्ये एषा प्रवर्तते इति प्रतिपादनं, कीदृशस्य लुकः प्राबल्यम् अनया परिभाषया बोध्यते इति निरूपणम्। एवं एते विचाराः अद्य अत्र प्रस्तूयन्ते। पूर्वम् अंतरंगानपि विधीन् बहिरंगो लुग्बाधते इति परिभाषायाः विषये चर्चा आरब्धा। तत्र परिभाषायाः प्रयोजनं गोमत्प्रियः इत्यत्र नुम्वारणम् इति निरूपितं। परिभाषायाः ज्ञापकमस्ति प्रत्ययोत्तरपदयोश्च इति सूत्रम् इति। ततः परम् उत्सर्गसमानदेशाः अपवादाः इति न्यायस्य शास्त्रे स्वीकारः अस्ति न वा इति विचार्य सप्रमाणं शास्त्रे स च न्यायः स्वीक्रियते इति निरूपितं। ततः परं हलन्तेभ्यः आचारक्विपु भवति न वा इति संदेहे हलन्तेभ्यः आचारक्विप् प्रत्ययः न भवति इति सप्रमाणं निरूपितं। सम्प्रति हरदत्ताचार्यस्य आशयः कः परिभाषायाः विषये? परिभाषायाः विषये इति कथनापेक्षया प्रत्ययोत्तरपदयोश्च इति सूत्रविषये हरदत्ताचार्याणाम् आशयः कथमस्ति इति इदानीं पश्यामः। हरदत्ताचार्यः एवं वदति, अंतरंगप्रवृत्तौ प्रत्यये उत्तरपदे च मपर्यन्त असंभवेन तदनुवृत्तिः व्यर्था सती ज्ञापिका इति तेषाम् आशयः अस्ति। तेषाम् आशयं वयं परिशीलयामश्चेत् एवं भाति। तव पुत्रः त्वत्पुत्रः, मम पुत्रः मत्पुत्रः इत्यादीनि रूपाणि अभिलषितानि। तत्र तव पुत्रः त्वत्पुत्रः इति विषये आदौ परिशीलयामः। युष्मद् ङसु पुत्रा सु इति अलौकिकविग्रहवाक्यं। षष्ठीसमासः तव पुत्रः त्वत्पुत्रः इत्यत्र तस्य अलौकिकविग्रहवाक्यं युष्मद् ङसु पुत्रा सु इति भवति। अत्र इदानीं ङस् प्रत्ययपरकत्वात् तव ममौ ङसि इति सूत्रेण युष्मच्छब्दस्य मपर्यन्तस्य तवादेशः प्राप्नोति। सुपोधातुप्रातिपदिकयोः इत्यनेन लुक् प्राप्नोति। तदा पदद्वयसम्बन्धी वर्णद्वयापेक्षत्वेन लुक् बहिरंगः भवति। केवल ङस् निमित्तकत्वेन तवादेशः खलु, अतः तवादेशः अंतरंगः भवति। वस्तुतः पूर्वं स च मपर्यन्तस्य भवति इत्युक्तं, परं किञ्चित् परिशीलयामश्चेत् तवादेशः अनेकाल् अस्ति। अतः अनेकाल् सित् सर्वस्य
इत्यनेन सर्वादेशः भवति। सर्वादेशे सति तव ङस् पुत्र सु इदानीं सुपोधातु प्रातिपदिकयोः इत्यनेन लुकि लुकेपि इदानीं मपर्यन्त एव नास्ति। यदा तव युष्मच्छब्दस्य मपर्यन्तस्य तवादेशबोधनार्थं सूत्रं खलु। अतः प्रकृते तव इति यदा जातं तदानीं मपर्यन्त एव नास्ति। मपर्यन्तस्यैव अभावेन मपर्यन्तानुवृत्तेः अत्र प्रयोजनं नास्ति। कदा विशेषणस्य अवसरः इति चेत् सम्भव्यविचाराभ्यां स्यात् खलु विशेषणम् अर्थवत् इति अभियुक्तानां वचनमस्ति। अत्र मपर्यन्त एव नास्ति, अतः मपर्यन्तानुवृत्तेः अत्र प्रयोजनं नास्ति। मम पुत्रः मत्पुत्रः इति षष्ठीसमासे अस्मद् ङस् पुत्रासु इत्यवस्थायां पूर्वोक्तरीत्या तव ममो ङसि इति सूत्रेण ममादेशः प्राप्नोति। सुपोधातु प्रातिपदिकयोः इत्यनेन लुक् प्राप्नोति। तदानीं पदद्वयसम्बन्धि समासाश्रितत्वेन लुक् बहिरङ्गः भवति। ङस्मात्रनिमित्तकत्वेन तवादेशः ममादेशः अन्तरङ्गः भवति। अतः इदानीं स च ममादेशः अनेकाल् अस्ति। अतः अनेकाल्सित् सर्वस्य इत्यनेन सर्वादेशः भवति। तथा चेत् इदानीं मम ङस् पुत्रासु इति भवति। इदानीम् अत्र मपर्यन्त एव अस्ति। मपर्यन्तस्य एव सत्वात् मपर्यन्तात् अधिकः कश्चिदस्ति चेत् तद्व्यावृत्त्यर्थं मपर्यन्तानुवृत्तेः आवश्यकता अस्ति। इदानीम् अत्रापि मपर्यन्त अधिकभागस्य असत्वात् अनुवृत्तिः व्यर्था। एवमेव त्वया कृतं त्वत्कृतम् इत्यत्र युष्मद् टा कृतासु अत्र तृतीया समासः। युष्मद् टा कृतासु इति स्थिते अत्र त्वमावेकवचने इत्यनेन त्वादेशः प्राप्नोति। सुपोधातु प्रातिपदिकयोः इत्यनेन लुक् प्राप्नोति। पदद्वयसम्बन्धि वर्णद्वयापेक्षत्वेन लुक् बहिरङ्गः भवति। प्रत्ययमात्रनिमित्तकत्वेन एकवचन प्रत्ययमात्रनिमित्तकत्वेन त्वादेशः अन्तरङ्गः भवति। अतः अन्तरङ्गत्वात् अत्र सर्वादेशे त्वादेशे सति त्वादेशः प्रवर्तते। एवमेव मया कृतं मत्कृतम् इत्यत्रापि एवं रीत्या एतेषु सर्वेषु स्थलेष्वपि अन्तरङ्गत्वात् अत्र आदेशाः प्रवर्तन्ते। अतः मपर्यन्तानुवृत्तेः प्रयोजनं किमपि नास्ति। मपर्यन्तानुवृत्तिः व्यर्था सति इं परिभाषां ज्ञापयति। ज्ञापिते तु प्रथमतः सुपोधातु प्रातिपदिकयोः इत्यनेन लुक् प्राप्नोति। अतः लुक् अनन्तरम् इदानीं मपर्यन्तस्यैव आदेशविधानार्थं सूत्रं चरितार्थम् इति। हरदत्तोक्तम् अयुक्तम् इति ग्रन्थकारः वदति। तत्र कारणं भवता तत्र पूर्वं किं प्रदर्शितं? तव पुत्रः त्वत्पुत्रः, मम पुत्रः मत्पुत्रः, त्वया कृतं त्वत्कृतं, मया कृतं मत्कृतम् इत्यादि स्थलेषु तव ममयोः अन्तरङ्गत्वम् उक्तं। प्रत्ययोत्तरपदयोश्च तव ममयोः अन्तरङ्गत्वम् उक्तं। तव ममयोः अन्तरङ्गत्वं वक्तुं शक्यते, परन्तु त्वमयोः अपेक्षया अत्र प्रत्ययोत्तरपदयोश्च इति सूत्रेण विशिष्य
प्रत्यये उत्तरपदे च त्वमयोः विधानेन अपवादशास्त्रं भवति प्रत्ययोत्तरपदयोश्च इति सूत्रम्। अतः प्रत्ययोत्तरपदयोश्च इति अपवादसूत्रविषये अन्तरङ्गापेक्षया अपवादशास्त्रस्य बलवत्वात् तत्र अन्तरङ्गत्वात् त्वमयोः प्राप्तिः अस्ति त्वमावेकवचनेन इत्यनेन इति वक्तुं न शक्यते। यतः यत्र अपवादशास्त्रस्य प्रवृत्तिप्राप्तिः भवति तादृशेषु स्थलेषु अन्तरङ्गशास्त्रस्य प्रवृत्तिः न भवति। कारणं परनित्य अन्तरङ्ग अपवादानाम् उत्तरोत्तरं बलीयः इत्यस्ति। अतः अन्तरङ्गापेक्षया अपवादशास्त्रस्य प्राबल्यबोधनेन अपवादशास्त्रेणैव तत्र व्यवस्था कर्तव्या। तथा चेत् इदानीं प्रत्ययोत्तरपदयोश्च इति सूत्रविषये तत्र त्वमावेकवचने इति सूत्रस्य अप्रवृत्या तत्र इदानीं यदि मपर्यन्तानुवृत्तिः नास्ति चेत् तदानीं विशिष्टस्य आदेशाः प्राप्नुवन्ति। अतः विशिष्टस्य आदेशवारणार्थं मपर्यन्तानुवृत्तिः सार्थिका भवति। अतः हरदत्तोक्तम् अयुक्तम् इति ग्रन्थकारस्य आशयः। वस्तुतः वार्तिककाररीत्यैव एषा परिभाषा ज्ञापकसिद्धा। तत्र उत्सर्गसमानदेशाः अपवादाः इति न्यायः तस्मिन्नणि च युष्माकास्माकौ इति सूत्रस्थ युष्माक अस्माकाद्यादेशविधानेन ज्ञापितः। अतः वार्तिककारमतरीत्या मपर्यन्तानुवृत्तिः व्यर्था सति इमां परिभाषां ज्ञापयति। अतः वार्तिककाररीत्या अस्याः परिभाषायाः ज्ञापकत्वं वक्तुं शक्यते। यतोहि वार्तिककारः एवमभिप्रैति एकस्य कार्यद्वययोगरूपविरोधे एव बाध्यबाधकभावः। अतः उत्सर्गसमानदेशापवादाः इति न्यायः वार्तिककाररीत्या फलति। तदानीमेव अस्याः ज्ञापकत्वं वक्तुं शक्यते। भाष्यकाररीत्या वयं परिशीलयामश्चेत् भाष्यकारमते विनापि विरोधं सत्यपि संभवे बाधनं भवति इति भाष्यकारस्य आशयः। अतः भाष्यकाररीत्या उत्सर्गसमानदेशाः अपवादाः इति न्यायः न फलति। अतः मपर्यन्तानुवृत्तेः वैरुध्यं न संभवति। अतः परिभाषायाः ज्ञापकत्वं वक्तुं न शक्यम्। अतः भाष्यकृन्मतरीत्या एषा परिभाषा वाचिनिकी नाम वचनरूपेण पठिता इत्येव भाष्यकाराणां निर्णयः। आश्चर्यमिदम् अत्र तावत् नागेशः भाष्यकारस्य आशयं न स्वीकरोति। ज्ञापकसिद्धत्वम् इति यत् वार्तिककाररीत्या संभवति तमेव आशयम् अत्र नागेशः स्वीकरोति। अत्र विषये तावत् भाष्यकाराणाम् अपेक्षया वार्तिककाराणाम् आशये एव उत्तमः इति परिभाषेन्दुशेखरकारः अभिप्रैति। अतः अस्याः परिभाषायाः ज्ञापकसिद्धत्वमेव इति ग्रन्थकर्तुः आशयः। अत्र कश्चन अन्यः अपि विचारः वर्तते। अनया परिभाषया लुकः प्राबल्यं बोध्यते। कीदृशस्य लुकः प्राबल्यं बोध्यते इति अग्रिमः कश्चन विचारः अस्ति। ततः पूर्वम् इदानीम् अनेन न्यायेन अनया परिभाषया सुपोधातुप्रातिपदिकयोः इति सूत्रविहित लुकः एव प्राबल्यं बोध्यते
इति केचन वदन्ति। कारणं तत्र गोमत्प्रियः इत्यत्र गोमत् सुप्रियासु इत्यवस्थायां हल्याभ्यो दीर्घास्त्रिस्य पृक्तं हल् इत्यनेन हलन्तात्परत्वेन विद्यमानस्य सुप्रत्ययस्य लोपः प्राप्नोति। सुपोधातु प्रातिपदिकयोः इत्यनेन उभयोः लुक् प्राप्नोति। अत्र इदानीं सुपोधातु प्रातिपदिकयोः इत्यनेन लुग् वा अथवा हल्याभ्यो दीर्घास्त्रिस्य पृक्तं हल् इत्यनेन लोपो वा इति संशय्य अनया परिभाषया सामासिकलुकः प्राबल्यं बोधितम्। अन्तरङ्गानुविधेन बहिरङ्गो लुग्बाधते इति। अतः एषा सुपोधातु प्रातिपदिकयोः इति सूत्रबोधितलुग्विषये एव प्रवर्तते इति केचन अभिप्रयन्ति। ते अत्र एकं भाष्यवचनमपि वार्तिककारवचनमपि भाष्यस्थम् एकं वार्तिककारवचनमपि प्रमाणत्वेन प्रदर्शयन्ति। तद्वचनं किम् इति परिशीलयामश्चेत् त्यदादिभ्यश्चेति वक्तव्यम् इति तत्र वार्तिककारस्य वचनमस्ति। वार्तिकस्य को वा अवसरः इति चेत् तद् ब्राह्मणकुलम् इत्यत्र तद् इति रूपसिद्धिः प्रयोजनम्। अत्र प्रयोगे ब्राह्मणकुलम् इति केवलं नपुंसकत्वस्फोरणाय, तद् इति नपुंसक विद्यमान तच्छब्दस्य प्रथम एकवचने सुप्रत्यये तद् स इति स्थिते अत्र विभक्तिपरकत्वात् त्यदादीनामः येषाम् अत्वं स्यात् विभक्तौ इत्यनेन अत्वं प्राप्नोति। स्वमोर्नपुंसकात् नपुंसकात् नपुंसके विद्यमानयोः स्वमोः लुक् स्यात् इत्यनेन लुक् प्राप्नोति। अत्वं कर्तव्यं वा लुक् कर्तव्यं वा इति चेत् तदा त्यदादिभ्यश्चेति वक्तव्यम् इति वार्तिकेन लुक् भवति इत्युक्तम्। अतः लुक् भवति। इदानीं लुकालुप्तत्वेन नलमताङ्गस्य इति निषेधात् प्रत्ययलक्षणं नास्ति। अतः प्रत्ययलक्षण अभावात् अत्वं न भवति। अतः तद् इति रूपं भवति इति तदिति रूप संपादनार्थं त्यदादिभ्यश्चेति वक्तव्यम् इति वार्तिकम् आरब्धम्। इदानीं यदि एषा परिभाषा अंतरंगानुविधीन् बहिरंगो लुक् बाधते इति परिभाषा यदि लुक् सामान्ये प्रवर्तेत तदा अनया परिभाषयैव लुकः बलवत्वं वक्तुं शक्यते खलु। लुकः बलवत्वबोधने सति तदिति रूपं सिद्ध्यत्येव। लुकालुप्तत्वात् प्रत्ययलक्षणाभावात् रूपं सिद्ध्यति। तर्हि एवं रीत्या रूपसिद्धौ वार्तिकस्य अवसर एव नास्ति। अनेन ज्ञायते इयं परिभाषा सुपोधातु प्रातिपदिकयोः इति सूत्रबोधित लुग्विषये एव प्रवर्तते। प्रकृते अत्र लुक् स्वमोर्नपुंसकादित्यनेन, अतः अत्र परिभाषा न प्रवर्तते इत्याशयं मनसि निधाय पृथक् त्यदादिभ्यश्चेति वार्तिकम् आरब्धम्। ग्रंथकारः वदति तन्न युक्तम् एषा परिभाषा सर्वेषु लुक्षु प्रवर्तते इति। इयं परिभाषा लुक् सामान्यस्य बलवत्वं बोधयति इति। अत्र च येङ् ह्रस्वात् सम्बुद्धेः नयासयोः इति सूत्रस्थ भाष्यकारवचनानि अस्माकं कृते प्रमाणानि सन्ति। तत्र प्रथमतः येङ् ह्रस्वात् सम्बुद्धेः इति सूत्रे
त्रपुशब्दस्य सम्बुद्धौ हे त्रपुसु इत्यत्र सोः सुप्रत्ययस्य एङ् सम्बुद्धेः इत्यनेन सुलोपः प्राप्नोति। स्वमोर्नपुंसकात् इत्यनेन लुक् प्राप्नोति। लुग्वा लोपो वा इत्याशङ्क्य वार्तिकमारब्धम्। अपृक्तसम्बुद्धिलोपाभ्यां लुग् विप्रतिषेधेन इति। अस्य वार्तिकस्य प्रत्याख्यानं नवा लोपलुकोः लुग्वारणाद् यथा अनडुह्यते इत्यनेन कृतम्। तत्र कैयटेन एवं व्याख्यातम्। अन्तरङ्गानपि विधीन् बाधमानः लुग् बलवान् इति अतुल्यबलेन लोपेन स्पर्धां नार्हति इति विप्रतिषेधो नोपन्यसनीयः इति। तत्र लुग्लोपयोः उभयोः तत्र विप्रतिषेधविचारः कृतः। परं लुग् इदानीं बलवान् अस्ति, लोपः दुर्बलः अस्ति, तुल्यबलयोः खलु विप्रतिषेधः कर्तव्यः। अतः अत्र विप्रतिषेधः कर्तुं न शक्यते इति। अनेन कैयटग्रन्थेन किं ज्ञायते? प्रकृते अत्र लुक् केन इति किञ्चित् परिशीलयामश्चेत् लुक् स्वमोर्नपुंसकादिचनेन लुक्, तस्यापि अन्तरङ्गानविधीन् बहिरङ्गो लुग् बाधते इति परिभाषायां स्वीकारः अस्ति। अतः तेन तस्य प्राबल्यमस्ति इति कैयटस्य आशयः। अतः लुक् सामान्यस्य अनेन बलवत्वं बोध्यते इति कैयटाचार्याणाम् आशयः अस्ति। अतः अत्र अनया परिभाषया लुकः बलवत्वम् उक्तम् इति कथनात् अत्र लुक् सामान्ये एषा परिभाषा प्रवर्तते। इदानीं हेत्रपु इत्यत्र लुकालुप्तत्वेन प्रत्ययलक्षण अभावात् गुणः न भवति, हेत्रपु इति रूपं भवति इति। द्वितीयं सूत्रमस्ति नयासयोः। तत्र सूत्रे भाष्ये एवं विचारः कृतः। अन्तरङ्गांश्च विधीन् सर्वोऽपि लुग् बाधते न तु सुब्लुगेव इत्युक्तं। तत्र प्रयोजनं सनीश्रंसः इति रूपसिद्धिः। सनीश्रंसः इति रूपं कथं भवति इति इदानीं पश्यामः। पुनः पुनः अतिशयेन स्रंसते इत्यर्थे स्रंसधातोः यङ् प्रत्ययः। यङ् प्रत्यये यङन्तात् पच अच् प्रत्ययः। अच् प्रत्यये स्रंस् या आ इति स्थिते संयङोः इत्यनेन यङन्तस्य द्वित्वं हलादिशेषः। अभ्यासस्य नीग्वञ्चुस्रंसध्वंसु इत्यादिना नीगागमः। यङोचिच इत्यनेन यङः लुक्। सनीस्रंसु आ सनीस्रंसः इति रूपं भवति। इदानीं सनीस्रंसु या आ सनीस्रंसु इति यङन्तस्य पूर्वभागः य यङ आ अच् सनीस्रंसु या आ इति स्थिते यङः ङित्वेन अनिदितां हलोपधायाः किङिति इत्यनेन नलोपः प्राप्नोति। यङोचिच इत्यनेन यङः लुक् प्राप्नोति। तदा पूर्वोपस्थितनिमित्तकत्वेन अन्तरङ्गत्वात् यङ् निमित्तकः नलोपः स्यात् खलु। वस्तुतः सनीस्रंसु य इत्यवस्थायां यङन्निमित्ति यङि विद्यमानङ्गित्वन्निमित्तीकृत्यैव अनिदितां हलोपदायाः ङिति इत्यनेन लोपः प्राप्नोति। अनन्तरं यङः लुक् तावत् अचन्निमित्तीकृत्य, अतः नलोपः अन्तरङ्गः भवति। परम्
अनया परिभाषया अंतरंगानविधीन् बहिरंगो लुग् बाधते इति परिभाषया यङोचि च इति लुकः बलवत्वं बोध्यते। बलवत्वे सति आदौ यङोचि च इत्यनेन लुग् भवति। लुग् भवति चेत् इदानीं प्रत्ययलक्षणं नास्ति, लुकालुप्तत्वेन प्रत्ययलक्षणं नास्ति, प्रत्ययलक्षण अभावात् अत्र इदानीम् अनिदितां फलोपदायः इति इत्यनेन नलोपः न भवति। अत्रापि लुकः प्राबल्यम् उक्तम् अनया परिभाषया। अयञ्च लुक् यङोचि च इति लुक्, अतः लुक् सामान्यस्य बलवत्वबोधनादेव शनिश्रंसः इति रूपं भवति। अन्यथा नलोपः नलोपे सति अनिष्टं रूपं स्यात्। अतः अयं लुक् सामान्यस्य बलवत्वं बोधयति इत्येव भाष्यकारस्य आशयः। पंचखट्वः इति रूपसिद्धिरपि अस्याः परिभाषायाः प्रयोजनं। तत् कथम् इति चेत् उच्यते पंचभिः खट्वाभिः क्रीतः इत्यर्थे तद्धितार्थोत्तरपदसमाहारे च इत्यनेन तद्धितार्थे विषये उत्तरपदे परतः समाहारे च वाच्ये दिक्संख्ये समस्येते इति सूत्रेण इत्यर्थकेन सूत्रेण तद्धितार्थे द्विगुसमासः। ततः तेन क्रीतम् इत्यनेन ठक् प्रत्ययः। पंचकट्वा इति अदन्तात् प्रातिपदिकात् अजाद्यतस्टाप् इत्यनेन टा प्रत्ययः भवति। टा प्रत्ययः तदानीं पंचखट्वा आ ठक् इति स्थिते इदानीं ठक् प्रत्ययस्य द्विगोर्लुगनपत्ये इत्यनेन द्विगोर्निमित्तं यत् तद्धितः अजादिः अरक्तविकारः प्राग्दीव्यतीयः तस्य लुक् स्यात् इत्यनेन ठक् प्रत्ययस्य लुक् लुकिसति पंचकट्वा आ इत्यस्ति। इदानीं लुक् तद्धितलुकी इत्यनेन तद्धितलुकिसति स्त्री प्रत्ययस्य लुक् स्यात् इत्यनेन टा प्रत्ययस्य लुकि पंचखट्वा इति भवति। तदानीं तस्य इदानीं सुबुत्पत्तौ ऋत्वे विसर्गे पंचखट्वः इति रूपं भवति। अत्र पंचखट्वा आ इत्यवस्थायां लुक्तद्धितलुकि इत्यनेन स्त्री प्रत्ययस्य टापः लुक् प्राप्नोति। अकस्सवर्णे दीर्घः इत्यनेन दीर्घः प्राप्नोति। सवर्णदीर्घः यद्यपि लुगपेक्षया घटकनिमित्तकत्वेन अन्तरङ्गः भवति, अतः सवर्णदीर्घः प्राप्नोति। यदि सवर्णदीर्घः भवति चेत् तदानीं पंचकट्वा इति भवति। इदानीं लुक्तद्धितलुकि इत्यनेन स्त्री प्रत्यये लुकि सति तदानीं पंचखट्व इति भवति। आकारः तत्र इदानीं मिलितः खलु, अतः टापः लुक् इति चेत् पंचकट्वा इत्यत्र पंचकट् आ इत्यस्य लुकिसति पंचखट्व इति भवति। अनया परिभाषया बहिरंगस्य लुकः प्राबल्यबोधनेन लुकि विशिष्टात् सुप्रत्यये पंचकट्वः इति रूपसिद्धिः भवति। अन्यथा पूर्वं सवर्णदीर्घे पंचखट्वा इति जाते अनन्तरं टापः लुकिसति पंचखट्व इति अनिष्टं रूपं स्यात्। उक्तञ्च कैयटेन कृतैकादेशस्य उक्तञ्च कैयटेन कृतैकादेशस्य लुकि आकारश्रवणं न स्यात् इति। एवं रीत्या कैयटेनैव लुक्सामान्ये एषा परिभाषा प्रवर्तते इत्युक्तम्। कैयटान्तर ग्रन्थविरोधोऽपि अत्र न ग्रन्थकर्ता प्रदर्शयति। तत् कथमिति
परिशीलयामः। तद्राजस्य बहुषु तेनैव स्त्रियाम् इति सूत्रभाष्ये कैयटाशयः एवं वर्तते। तेनैव लुगपेक्षया लुकः बलवत्वम् उक्तम्। तत्र इत्थं स्थितिः वर्तते। अंगानां राजानः इत्यर्थे राजदेशवाचकेभ्यः अण् प्रत्ययः विहितः। तस्य बहुवचने तद्राजस्य बहुषु तेनैव स्त्रियाम् इत्यनेन लुग् भवति। अतः अंगाः इति रूपं भवति। अंग इत्यस्य अंगानां राजानः इत्यर्थे ते तद्राजाः इत्यनेन लुकि सति इदानीं तद्राजस्य बहुषु तेनैव स्त्रियाम् इत्यनेन लुकि अंगाः इति रूपं भवति। आंगः आंगौ अंगाः इति शब्दरूपाणि भवन्ति। अंगान् अतिक्रान्तः अत्यंगः इति अत्यादयः क्रान्ताद्यर्थे द्वितीयया इत्यनेन समासः। अत्र पदावधिके अन्वाख्याने अतिसु अंग अण् शस् अंग इत्यस्मात् अण् प्रत्ययः कृतः तदनन्तरं बहुवचने शस् इति स्थिते तद्राजस्य बहुषु तेनैव स्त्रियाम् इत्यनेन अणः लुक् प्राप्नोति। सुपोधातु प्रातिपदिकयोः इत्यनेन लुक् प्राप्नोति। अणः अपि तद्राजस्य बहुषु तेनैव स्त्रियाम् इत्यनेन लुक् प्राप्नोति। सुपोधातु प्रातिपदिकयोः इत्यनेन शशः लुक् प्राप्नोति। एकपदापेक्षत्वेन तद्राजलुकु अन्तरङ्गः। अपरनिमित्तकत्वेन सामासिकलुगपि अन्तरङ्गः। एकमेव पदं खलु अत्र, अतः अपरनिमित्तकत्वेन सामासिकलुगपि अन्तरङ्गः। अतः आन्तरङ्गपरिभाषया अत्र वारयितुं न शक्यते। आन्तरङ्गपरिभाषा न प्रवर्तते। अतः यदा अन्तरङ्गपरिभाषा न प्रवर्तते तदानीं परत्वं वा अन्यद् द्रष्टव्यं। तत्र परत्वात् सुपोधातु प्रातिपदिकयोः इत्यनेन सामासिके लुकि नलवताङ्गस्य इति प्रत्ययलक्षणप्रतिषेधात् बहुवचनपरत्वाभावेन तद्राजस्य इति लुक् न स्यात्। बहुवचनपरत्वं नास्ति इति मत्वा तद्राजस्य लुक् न प्राप्नोति इत्याशङ्क्य बहुत्वे लुग्वक्तव्यः। बहुत्वे लुग्वक्तव्यः इत्युक्तं। बहुवचने इत्युच्यते न च अत्र बहुवचनं पश्यामः इति भाष्ये शङ्का कृता। तत्र भाष्यव्याख्यानसन्दर्भे कैयटेन एवं लिखितम्। अन्तरङ्गानपि विधीन् सुपोधातु प्रातिपदिकयोः इत्ययं लुक् प्रत्ययोत्तरपदयोश्चेति ज्ञापकात् अस्यैवात्र संभवात् बाधते इति भावः। अनेन न्यायेन तद्राज लुक् शुभ्लुकः बाधकः भविष्यति इति उक्तवान्। अतः शुभ्लुगपेक्षया तद्राजलुकः बलवत्वं वक्तुम् अशक्यम् इति तदाशयः। अनेन वचनेन किं ज्ञायते इति चेत् अनया परिभाषया शुभ्लुक एव बलवत्वं बोध्यते इति। तत्र कैयटोक्तं व्याख्यानम् अयुक्तम् इति ग्रन्थकारः वदति। तत्र कारणं लुगपेक्षया लुकः बलवत्वं वक्तुं न शक्यते भो इति ग्रन्थकर्तुः आशयः। प्रागुक्त तद्राजस्य इत्यादि सूत्रस्थ भाष्य प्रामाण्यात् प्रत्ययोत्तरपदयोश्च इति सूत्र ज्ञापितत्वाच्च लुगतिरिक्त कार्यान्तरापेक्षयैव लुकः बलवत्वं वक्तुं शक्यं न तु लुगपेक्षया लुकः। अतः कैयटोक्त व्याख्या अयुक्ता। अनया परिभाषया अंतरंग निमित्त विनाशकस्य लुकः प्राबल्यं बोध्यते
इति ग्रन्थकारः अभिप्रैति। अयमेकः विशिष्टः अंशः। तेन अर्नुहि इति रूपसिद्धिः प्रयोजनम् इत्यपि प्रतिपादयति। तत् कथम् इति चेत् तानादिकः अस्ति ऋणधातुः, तस्य लोट् मध्यमपुरुष एकवचने शिप्रत्यये, शिप्रत्ययस्य शेर्ह्यपि च इत्यनेन हियादेशः, हियादेशे ऋणु हि इति स्थिते अयं च तानादिकः अस्ति, अतः तनादिक्रियेभ्यौः इत्यनेन उ विकरणः, ऋणु उ हि इति स्थिते उप्रत्ययस्य आर्धधातुकसंज्ञा अस्ति, अतः आर्धातुकसंज्ञां निमित्तीकृत्य पुगन्तलघुपदस्य च इत्यनेन ऋकारस्य गुणः प्राप्नोति। उतश्च प्रत्ययाद संयोगपूर्वात्, असंयोगपूर्वः यः प्रत्यय उकारः तदन्ताङ्गात् परस्य हेः लुक् स्यात् इत्यनेन हेः लुक् प्राप्नोति। तदा अनया परिभाषया लुकः बलवत्वबोधनेन पूर्वोक्तम् अर्नुहि इति रूपं न सिद्ध्यति। अतः अन्तरङ्गनिमित्तविनाशकस्य लुकः प्राबल्यम् इति स्वीक्रियते। अत्र लुकः अन्तरङ्गनिमित्तविनाशकत्वं नास्ति, यतः लुक्यपि उप्रत्ययन्निमित्तीकृत्य खलु गुणः प्राप्नोति, अतः गुणस्य प्राप्तिः अस्त्येव। अतः अयं च लुकु अन्तरङ्गनिमित्तविनाशकः नास्ति, अतः अत्र लुकः बलवत्वं न बोध्यते। अतः गुणे रपरत्वे अर्णु इति जाते इदानीं संयोगपूर्वकत्वात् असंयोगपूर्वकस्यैव हेः लुक् इति कथनात् संयोगपूर्वकत्वात् हेः लुक् न भवति, अर्नुहि इति रूपं सिद्ध्यति। अन्तरङ्गनिमित्तविनाशकस्य लुकः तत्प्रयोजकसमासस्य प्रातिपदिकत्वस्य च प्राबल्यमपि अनया परिभाषया बोध्यते इति ग्रन्थकारस्य पंक्तिः अस्ति। तेन गोमत्प्रियः इत्यत्र समासात् प्रातिपदिकत्वाच्च प्राक् हल्यादिलोपः न भवति, अतः नुमादयः न भवन्ति। अन्यथा अन्तरङ्गहल्यादिलोपापेक्षया सामासिकलुकः प्राबल्यबोधनेपि लुक्प्रयोजकस्य समासस्य तदभावात् तदपेक्षया अन्तरङ्गत्वात् पूर्वं हल्यादिलोपे नुमादयः स्युः। इदानीं हल्यादिलोपस्य एकपदापेक्षत्वेन बहिरङ्गत्वं, समासस्य पदद्वयापेक्षितत्वेन बहिरङ्गत्वम् अस्ति। अतः परिभाषाघटकं लुक्पदं समासस्य प्रातिपदिकत्वस्य च स्वप्रयोजकत्वसम्बन्धेन सम्बन्धिनः बाधकत्वे उपलक्षणम्। तेन अनया समासादीनामपि प्राबल्यबोधनात् हल्यादिलोपबाधकत्वं सिद्ध्यति। परिभाषायाः निष्कृष्टः अर्थः इत्थं फलति। अन्तरङ्गनिमित्तविनाशकस्य लुकः तत्प्रयोजकसमासस्य प्रातिपदिकत्वस्य च बहिरङ्गत्वेपि प्राबल्यं वक्तव्यम् इति परिभाषायाः निष्कृष्टः अर्थः।